ओम श्री गंगणपतये नमः। अथ श्री हनुमान अष्टोत्तरशतनाम स्तोत्रम्। आंजनेयो महावीरो हनुमान मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्रा प्रदायकः। अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः। परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः। सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रुमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः। कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। सञ्चलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः। कारागृहविमुक्त च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूताप्रतापवान्। वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशासनः। विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः। लङ्किनी भञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहका। सुग्रीवसचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेज रामचूडामणिप्रदः। कामरूपी पिङ्गलाक्षो वादिमैनाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः। रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः। चतुर्बाहुर्दीनबन्धुः महात्मा भक्तवत्सलः सञ्जीवन् गाहर्ता शुचिर्वाग्मीदृढव्रतः। कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत। योगी रामकथालोलः सीतान्वेषणपण्डिता वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः। इन्द्रजित्प्रहितामोह ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः। दशबाहुलोकपूज्यो जाम्बवत्प्रीतिवर्धना सीता समेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं। या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। आंजनेयो महावीरो हनुमान मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्रा प्रदायकः। अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः
परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्त च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूताप्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशासनः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किनी भञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहका सुग्रीवसचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेज रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वादिमैनाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुः महात्मा भक्तवत्सलः सञ्जीवन् गाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डिता वज्रदंष्ट्रो वज्रनभो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोह ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धना सीता समेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामानुवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः
सर्वरोगहरः प्रभु बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् चञ्चलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्त च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूताप्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशासनः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किनी भञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहका सुग्रीवसचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेज रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वादिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभूवागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धु महात्मा भक्तवत्सलः सञ्जीवन् गाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डिता वज्रदंष्ट्रो वज्रनको रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोह ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जाम्बवत्प्रीतिवर्धना सीता समेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं या पठे शृणुयान् नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् चञ्चलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्त च शृङ्खलाबन्धमोचकः
सागरोत्तारकः प्राज्ञो रामदूता प्रतापवान् वानरः केसरीसुता सीताशोकनिवारकः अंजनागर्भसम्भूतो वालार्कसदृशासनः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किनी भञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहका सुग्रीवसचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेज रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वाद्यमैनाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोला सीतान्वेषणपण्डिता वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोह ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धना सीता समेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं य पठे शृणुयात् नित्यं सर्वान् कामानुवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्त च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूता प्रतापवान् वानरः केसरीसुता सीताशोकनिवारकः अंजनागर्भसम्भूतो वालार्कसदृशासनः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः
पंचवक्त्रो महातपाः लंकिनी भंजना श्रीमान् सिंहिका प्राणभंजना गंधमादन शैलस्थो लंकापुरविदाहका सुग्रीव सचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वादिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर् महात्मा भक्तवत्सलः सञ्जीवन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोला सीतान्वेषण पंडिता वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोह ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धना सीता समेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं य पठे शृणुयात् नित्यं सर्वान् कामानुवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्त च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूताप्रतापवान् वानरः केसरीसुता सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशासनः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पंचवक्त्रो महातपाः लंकिनी भंजना श्रीमान् सिंहिका प्राणभंजना गंधमादन शैलस्थो लंकापुरविदाहका सुग्रीव सचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वादिमैनाकपूजितः कवलीकृतमार्ताण्ड
मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर् महात्मा भक्तवत्सलः सञ्जीवन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोला सीतान्वेषण पंडिता वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोह ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जाम्बवत्प्रीतिवर्धना सीता समेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्त च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूताप्रतापवान् वानरः केसरीसुता सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशासनः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किनी भञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहका सुग्रीवसचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेज रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वादिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर् महात्मा भक्तवत्सलः सञ्जीवन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता
प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोला सीतान्वेषण पंडिता वज्रदंष्ट्रो वज्रनको रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोह ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जाम्बवत्प्रीतिवर्धना सीता समेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामानुवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता पर्यन्तप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्त च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूताप्रतापवान् वानरः केसरीसुता सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशासनः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किनी भञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहका सुग्रीवसचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेज रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वादिमैनाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुः महात्मा भक्तवत्सलः सञ्जीवन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोला सीतान्वेषण पंडिता वज्रदंष्ट्रो वज्रनको रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोह ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जाम्बवत्प्रीतिवर्धना सीता समेत श्रीराम पादसेवाधुरन्धरः
इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्त च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूता प्रतापवान् वानरः केसरीसुता सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशासनः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किनीभञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहका सुग्रीवसचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेज रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वादिमैनाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धु महात्मा भक्तवत्सलः सञ्जीवन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोला सीतान्वेषणपण्डिता वज्रदंष्ट्रो वज्रनको रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोह ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च
रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्त च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूताप्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशासनः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किनीभञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहका सुग्रीवसचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेज रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वादिमैनाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुः महात्मा भक्तवत्सलः सञ्जीवन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोला सीतान्वेषणपण्डिता वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोह ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जाम्बवत्प्रीतिवर्धना सीता समेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं य पठे शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा
कपीश्वरो महाकाय सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्त च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूताप्रतापवान् वानरः केसरीसुता सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशासनः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किनी भञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहका सुग्रीवसचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेज रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वादिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन् गाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोला सीतान्वेषणपण्डिता वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोह ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्।